वार्ते शताब्दे अस्मिन् वर्तमाने व्यावहारिके प्रभवादि षट्याः संवत्सराणां मध्ये पुरोधि नाम संवत्सरे अस्य यजमानस्य கோத்திரம், பேர், நட்சத்திரம், குழந்தை பேர், நட்சத்திரம், குடும்பத்தார் பேர்லாம் சொல்லிக்கோங்க. ஆமாங்க, கோவில் கமிட்டி மெம்பர்ஸ் பேர் இருந்தா படிக்கலாம். अस्य यजमानस्य रेवती नामदेवस्य, रविचन्द्र नामदेवस्य, सेल्वन् नामदेवस्य, मरळि नामदेवस्य, रविचन्द्र नामदेवस्य, கருணா நாமதேவஸ்ய, பார்த்திப நாமதேவஸ்ய, சக்திவேல் நாமதேவஸ்ய, பாலு நாமதேவஸ்ய, முரளி நாமதேவ, குணசேகர நாமதேவஸ்ய, दयाल नामदेवस्य, राजेन्द्र नामदेवस्य, नरेश कुमार नामदेवस्य, शेखर नामदेवस्य, पुरुषोत्तम नामदेवस्य, उदयकुमार नामदेवस्य, जानकीराम नामदेवस्य सह कुटुम्बानां क्षेमस्थैर्य वीर्य विजय आयुर् आरोग्य अभिवृद्ध्यर्थं धर्मादेटकां सिद्ध्यर्थं मरो सिद्ध्यर्थम् अष्टलक्ष्मी कटाक्ष सिद्ध्यर्थम् आदित्याय नवग्रह दोषा निवर्त्यर्थं பொன்மான் சித்தர் சுவாமி பரிபூர்ண கடாட்ச சித்தியர்த்தம் சத்தியபுரீஸ்வர சுவாமி பரிபூர்ண கடாட்ச சித்தியர்த்தம் மகாலட்சுமி கடாட்ச சித்தியர்த்தம் சகல ஐஸ்வர்ய கடாட்ச சித்தியர்த்தம் மகாதேவி பரிபூர்ண கடாட்ச சித்தியர்த்தம் குலதேவதா குலதேவதா பரிபூர்ண கடாட்ச சித்தியர்த்தம் ராமதேவதா வீரபத்ர காளி பரிபூர்ண கடாட்ச சித்தியர்த்தம். கிராம வீரபாத்திரகாளி அம்பிகா பரிபூர்ண கடாட்ச சித்தியர்த்தம் வீரமாகாளி வீரபத்ரகாளி அம்பிகை பரிபூர்ண கடாட்ச சித்தியர்த்தம் சகல தேவதாभ्यो கிராம தேவதாभ्यो பரிபூர்ண கடாட்ச சித்தியர்த்தம் சகல காரிய சித்தியர்த்தம் மகாகணபதி பரிபூர்ண கடாட்ச சித்தியர்த்தம் ருத்ரகணபதி பரிபூர்ண கடாட்ச சித்தியர்த்தம் நிர்வாஸ்தான மகாதேவதாभ्यो பரிபூர்ண கடாட்ச சித்தியர்த்தம் ஆயி தேவிகான மகாதேவதாभ्यो பரிபூர்ண கடாட்ச சித்தியர்த்தம் கிராமஜனானாம் இல்லை, இல்லை, சித்தர். होन्नाळ् सप्तमवर्ष गुरुपूजा आरम्भकाले पूर्वाङ्गपूजानां, कलशपूजानां, गणपतिहोमाख्य, लक्ष्मीहोमाख्य, सुदर्शन धन्वन्तरि आदित्यादि नवग्रह नक्षत्र होमाख्य पूजा अद्य करिष्ये। அப்படியே எல்லாத்தையும் தட்டில் வாங்கிடுங்க. ஓம். ஓம் கணானாம் கணபதி அனுஸ்வாரூபம், गणपति देवता ओम गं गणपतये नमः। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। एकदन्तं चतुरन्तं वासुदेवाय तत्सर्वप्रपत्तिर्माणभूतिगतजं दत्तं लम्बोदरं गणपतवाचं ओम श्री क्रीं क्लीं रुद्रगणपतये स्वाहा। ओम श्री क्लीं क्लीं गणपतये स्वाहा। ओम श्री क्लीं क्लीं महागणपतये स्वाहा। ओम श्री क्लीं क्लीं गणपतये ओम श्री क्लीं क्लीं गणपतये महागणपतये स्वाहा। सर्वजनमेव स्वाहा। सर्वेषां भक्तजनानां सककुटुम्बानां अनुकूलं प्रयच्छ प्रयच्छ प्रतिकूलपातेनाद्य सर्वसम्पदो वर्धे वर्धय सर्वत्र विजयं प्रयच्छ प्रयच्छ। ओम श्रीं ह्रीं क्लीं गं गणपतये वरवरद सर्वजनमेव सुमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं गं गणपतये वरवरद सर्वजनमेव सुमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं गं गणपतये वरवरद सर्वजनमेव सुमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं गं गणपतये वरवरद सर्वजनमेव सुमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं गं गणपतये वरवरद सर्वजनमेव सुमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं गं गणपतये वरवरद सर्वजनमेव सुमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं गं गणपतये वरवरद सर्वजनमेव सुमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं गं गणपतये वरवरद सर्वजनमेव सुमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं गं गणपतये वरवरद सर्वजनमेव सुमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं गं गणपतये वरवरद सर्वजनमेव सुमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं गं गणपतये वरवरद सर्वजनमेव सुमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं गं गणपतये वरवरद सर्वजनमेव सुमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं गं गणपतये वरवरद सर्वजनमेव सुमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं गं गणपतये वरवरद सर्वजनमेव सुमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं गं गणपतये वरवरद सर्वजनमेव सुमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं गं गणपतये वरवरद सर्वजनमेव सुमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं गं गणपतये वरवरद सर्वजनमेव सुमानाय स्वाहा। ओम श्रीं ह्रीं क्लीं गं श्रीं नमो भगवते महालक्ष्मी वरवरदे गं श्रीं बोधे स्वाहा। ओम श्रीं ह्रीं क्लीं गं श्रीं नमो भगवते महालक्ष्मी वरवरदे गं श्रीं बोधे स्वाहा। ओम श्रीं ह्रीं क्लीं गं श्रीं नमो भगवते महालक्ष्मी वरवरदे गं श्रीं बोधे स्वाहा। ओम श्रीं ह्रीं क्लीं गं श्रीं नमो भगवते महालक्ष्मी वरवरदे गं श्रीं विबोधे स्वाहा। ओम श्रीं ह्रीं क्लीं गं श्रीं नमो भगवते महालक्ष्मी वरवरदे गं श्रीं विबोधे स्वाहा। ओम श्रीं ह्रीं क्लीं गं श्रीं नमो भगवते महालक्ष्मी वरवरदे गं श्रीं विबोधे स्वाहा। ओम श्रीं ह्रीं क्लीं गं श्रीं नमो भगवते महालक्ष्मी वरवरदे गं श्रीं विबोधे स्वाहा। ओम श्रीं ह्रीं क्लीं गं श्रीं नमो भगवते महालक्ष्मी वरवरदे गं श्रीं विबोधे स्वाहा। ओम श्रीं ह्रीं क्लीं गं श्रीं नमो भगवते महालक्ष्मी वरवरदे गं श्रीं विबोधे स्वाहा। ओम श्रीं ह्रीं क्लीं गं श्रीं नमो भगवते महालक्ष्मी वरवरदे गं श्रीं विबोधे स्वाहा। ओम श्रीं ह्रीं क्लीं गं श्रीं नमो भगवते महालक्ष्मी वरवरदे गं श्रीं विबोधे स्वाहा। ओम श्रीं ह्रीं क्लीं गं श्रीं नमो भगवते महालक्ष्मी वरवरदे गं श्रीं विबोधे स्वाहा। ओम नमो हिरण्माय नमो इद सर्वसंकट निवाय ओम स्वाहा। ओम नमो हिरण्माय नमो इद सर्वसंकट निवाय निवाय ओम स्वाहा। ओम नमो हिरण्माय नमो इद सर्वसंकट निवाय निवाय ओम स्वाहा। ओम नमो हिरण्माय नमो इद सर्वसंकट निवाय निवाय ओम स्वाहा। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् स्वाहा। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् स्वाहा। ओम एकदन्ताय विद्महे। धर्मसन्धायिनी तन्नो धर्मे प्रचोदयात् स्वाहा। ओम वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा स्वाहा। ओम वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा स्वाहा। ओम वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा स्वाहा। ओम नमो ओम कृष्णाय ओम नमो भगवते महासुदर्शनाय नेत्रे बालापरीताय सत्कृष्णोगणाय ब्रह्मणे परं ज्योतिषे स्वाहा। ओम क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमूर्णाय परमात्मने परकर्म मन्त्रयन्त्रतन्त्रौषध अस्त्रशस्त्राणि सुन्दरं।